उद्वेति सुभग इत्यस्य सूक्थस्य मैत्रावरुणिर्वसिष्ठषिः सूर्यो देवता त्रिष्टुच्छन्दः जपे विनियोगः ॐ उद्वेति सुभगो विश्वचक्षुः साधारणः सूर्यो चक्षुमित्रस्य वरुणस्य देवश्चर्मे वयः समविव्यक्तमांसि उद्वे एति प्रसवेता जनानाम् सूर्यस्य एतशो युक्तः विभ्राजामान उषसा आमुपस्था आद्रे एत्यनुमध्यमा आनः एष मे एदेवः साविता च छन्दयः सामानम् न प्रामिनाति धामा दिवो रुक्म ऊरुचक्षा उदे एति दूरे अर्थस्तरणिर्भ्राजमानः नो नञ्जनाः सूर्येण प्रसोदा अयन्नर्था आनिक्रणवन्नपा उदुत्यदित्यस्य सोद्धस्य मयि सूर्यो देवता जपे विनियोगः ॐ उदुत्यद्दर्शतं वपुर्विव एति प्रतिह्वरे यदे एमाशुर्वहाति देव एताशो विश्वस्मै चक्षासे अनम् ष्णस्येर्ष्णो जगातस्तस्थुषस्पतिम् समया विश्वमारजाः सप्त स्वसाय सूर्यम् वः देहरितो रथे तच्चक्षुर्देव हितं शुक्रमुच्चरात् पश्येम शरदः शतम् जीवे एम शरद शतम् ॐ शान्ते शान्ते शान्तिः नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यल्मण्डलम् दीप्त्यकरम् विशालम् आन्ध्रमालाधरम् शङ्खम् चक्राब्दायुधारिणम् श्रीनरसिंहम् महावीरम् नमामीर्णमुक्तश्चर्यमेतदभिवीक्षितु काम एष राज्ञा सहैव निरग प्रभावः क्षेत्रम् च कूटमति श्रीनारसिंह जगतः कुरु सुप्रभातम् यम् मण्डलम् गूढमति प्रबोधम् धर्मस्य वृद्धिम् कुरुते जनानाम् यत् सर्वपापक्षयकारणम् च पुनः तु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् व्याधि विनाशलक्षम् यर्ग्यदुःसामसु सम्प्रगीतम् प्रकाशित च माम् विदुर्वरेण्यम् यन्मण्डलम् वदन्ति गायन्ति यच्चारण यद्योगिनो योगजुषाञ्च सङ्घा पुना तु माम् तत्स विदुर्वरेण्यम् यन्मण्डलम् सर्वजनैश्च पूरितम् ज्योतिश्च कुर्यादिहमर्त्यलोके यत्काल कालाद्यमनादिरूपम् पुना तु माम् तत्स विदुर्वरेण्यम् यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरञ्जनाना